ஸ்ரீபாதுகாசகஸ்ரம் நிர்வேதபத்ததிः தொடர்கிறது. ஸ்ரீமான் வேங்கடநாதார்யः கவிதார்க்கிககேசரி வேதாந்தாச்சார்யவர்யோ மே சந்நிதத்தாம் சதா ஹ்ருதி. अच्छेद्यया विषय अच्छेद्यया विषय अच्छेद्यया विषय वागुरया निबद्धान् वागुरया निबद्धान् वागुरया निबद्धान् दीनान् जनार्दनपदावनी दीनान् जनार्दनपदावनी दीनान् जनार्दनपदावनी सत्पथस्था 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 प्रायः क्रमेण भवति प्रायः क्रमेण भवति प्रायः क्रमेण भवति परिगृह्यमौळौ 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 कालेन मोचयति नः कालेन मोचयति नः कालेन मोचयति नः कृपया सनाथा कृपया सनाथा कृपया सनाथा संवाहिकाचरणयोः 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 मणिपादरक्षे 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 देवस्य रङ्गवसतेः देवस्य रङ्गवसतेः देवस्य रङ्गवसतेः दयिताननुत्वं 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 कस्त्वां निवारयितुं कस्त्वां निवारयितुं कस्त्वां निवारयितुम् अर्हति यो जयन्तीम् अर्हति यो जयन्तीम् अर्हति यो जयन्तीम् महतत्सु तद्गुणगणेषु मातस्सु तद्गुणगणेषु मातस्सु तद्गुणगणेषु ममापराधान् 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 किं वा भविष्यति परम् किं वा भविष्यति परम् किं वा भविष्यति परम् कलुषैकवृत्तेः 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 एतावताप्यनुपजातम् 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 अनेहसा मे अनेहसा मे अनेहसा मे एकं तदस्ति यदि पश्यसि एकं तदस्ति यदि पश्यसि एकं तदस्ति यदि पश्यसि पादुके ते पादुके ते पादुके ते पद्मासहाय पदपङ्कज पद्मासहाय पदपङ्कज पद्मासहाय पदपङ्कज भोगसाम्यं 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 विविधविषयचिन्ता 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 सन्तताभिश्चिरं मां सन्तताभिश्चिरं मां सन्तताभिश्चिरं मां जनितकलुषमित्तं जनितकलुषमित्थं जनितकलुषमित्थं देवि दुर्वासनाभिः देवि दुर्वासनाभिः देवि दुर्वासनाभिः पदसरसिजयोत्स्वं पदसरसि जयोस्त्वं पदसरसि जयोस्त्वं
पादुके रङ्गभर्तुः पादुके रङ्गभर्तुः पादुके रङ्गभर्तुः परिमळपरिवाहैः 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 पावनैर्वासयेथाः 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 शरणमधिगतस्त्वाम् शरणमधिगतस्त्वां शार्ङ्गिणः पादरक्षे शार्ङ्गिणः पादरक्षे सकृदपि विनियुक्तम् सकृदपि विनियुक्तं त्वत्सपर्याधिकारे त्वत्सपर्याधिकारे पुनरपि कथमेनम् पुनरपि कथमेनं हस्तमुत्थानयेयम् हस्तमुत्तानयेयम् धनमदमुदितानाम् धनमदमुदितानां मानवानां समाजे मानवानां समाजे यदि किमपि समीहे यदि किमपि समीहे कर्म कर्तुं यथावत् कर्म कर्तुं यथावत् प्रतिपदमुपजातैः प्रतिपदमुपजातैः प्रत्यवेयां निमित्तैः प्रत्यवेयां निमित्तैः अवधिरसि यदि त्वम् अवधिरसि यदि त्वं तत्र नैमित्तिकानां शरणमिह न किं मे शौरिपादावनिस्याः अन्तर्लीनैरघपरिकरैः आविलाचित्तवृत्तिः शब्दादीनां परवशतया दुर्जयानीन्द्रियाणि विष्णोः पादप्रणयिनि चिरात् अस्य मे दुःखसिन्धोः पारं प्राप्यं भवति परया विद्यया वा त्वया वा गोमायूनां मलयपवने तस्कराणां हिमांशौ
तस्कराणां हिमांशौ तस्कराणां हिमांशौ दुर्वृत्तानां सुचरितमये दुर्वृत्तानां सुचरितमये दुर्वृत्तानां सुचरितमये सत्पते त्वत्सनाथे सत्पथे त्वत्सनाथे सत्पथे त्वत्सनाथे तत्त्वज्ञाने तरलमनसां तत्त्वज्ञाने तरलमनसां तत्त्वज्ञाने तरलमनसां शार्ङ्गिणः पादरक्षे शार्ङ्गिणः पादरक्षे शार्ङ्गिणः पादरक्षे नित्योद्वेगो भवति नियतः नित्योद्वेगो भवति नियतः नित्योद्वेगो भवति नियतः ईदृशी दुर्विनीतिः ईदृशी दुर्विनीतिः ईदृशी दुर्विनीतिः काले जन्तून् कलुषकरणे काले जन्तून् कलुषकरणे काले जन्तून् कलुषकरणे क्षिप्रमाकारयन्त्याः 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 घोरं नाहं यमपरिषदः घोरं नाहं यमपरिषदः घोरं नाहं यमपरिषदः घोषमाकर्णयेयम् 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 श्रीमद्रङ्गेश्वरचरणयोः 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 अन्तरङ्गैः प्रयुक्तम् अन्तरङ्गैः प्रयुक्तम् अन्तरङ्गैः प्रयुक्तम् सेवाह्वानं सपदि शृणुयाम् सेवाह्वानं सपदि शृणुयाम् सेवाह्वानं सपदि शृणुयाम् पादुकासेवकेति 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 पाषाणकल्पमन्ते परिचित पाषाणकल्पमन्ते परिचित पाषाणकल्पमन्ते परिचित गौतमपरिग्रहण्यायात् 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 पतिपदपरिशरणार्हम् पतिपदपरिचरणार्हम् पतिपदपरिचरणार्हम् परिणमय मुकुन्द पदरक्षिणि माम् परिणमय मुकुन्द पदरक्षिणि माम् परिणमय मुकुन्द पदरक्षिणि माम् निर्वेदपत्तदिः मुत्तिट्रु कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।